अथ भावनिष्पत्तिस्थलम् भावः प्रतीयमानोऽपि भावः प्रतीयमानोऽपि परकाये तु कल्पितः परकाये तु कल्पितः शुक्तौ रजतवद्यस्माद् तौ रजतवद्यस्माद् भावनिष्पत्तिमानयम् भावनिष्पत्तिमानयम् भावेन नास्ति सम्बन्धः भावेन नास्ति सम्बन्धः केवलज्ञानयोगिनः केवलज्ञ तथापि भावं कुर्वीत तथापि भावं कुर्वीत शिवे संसारमोचके शिवे संसारमोचके परिपूर्णप्रबोधेऽपि परिपूर्ण प्रबोधेऽपि भावं शम्भौनवर्जये भावं शम्भो न वर्जयेत् <Sessizit> भावोहि <ही> निहितस्तस्मिन् <Sessizit> भावोहि <ही> निहितस्तस्मिन् <Sessizit> भवसागरतारकः <भावा> <Sessizit> भवसागरतारकः <भावा> <Sessizit> निवर्त्य जन्मजं दुःखम् निवर्त्य जन्मजं दुःखम् भावश्चैवो निवर्तते भावश्चैवो निवर्तते यथा काष्ठादिकम् दग्ध्वा यथा काष्ठादिकम् दग्ध्वा स्वयं शाम्यति पावकः स्वयं शाम्यति पावकः प्रकाशिते शिवानन्दे प्रकाशिते शिवानन्दे तद्भावः किं प्रयोजनम् भावैः किम् प्रयोजनम् सिद्धे साध्ये चिरेणापि सिद्धे साध्ये चिरेणापि साधनैः किम् प्रयोजनम् साधनैः किम् प्रयोजनम् ये शिवे भावे एकीकृते शिवे संयमी विस्मितात्मसमावेशः विस्मितात्मसमावेशः शिवभावे विभासते शिवभावे विभासते न भावे न विना ज्ञानम् न भावे न विना ज्ञानम् न भावो ज्ञान मन्तरा न भावो ज्ञानमन्तरा मोक्षायकारणम् प्रोक्तम् मोक्षायकारणम् प्रोक्तम् तस्मादुभयमाश्रयेत् तस्मादुभयमाश्रयेत् इति भावनिष्पत्तिस्थलम्